नमस्कारः। ईपीजी पाठशालायां भवतां समेषां पुनरेकवारं स्वागतम्। ज्योतिषशास्त्राधारिते षोडशे पत्रे लघुपाराशरी इत्याख्यस्य ग्रन्थस्य अन्तिमेऽध्याये भवतां समेषां स्वागतम्। मित्राणि, गते चतुर्थे पाठे आयुर्दायविषये विस्तरेण भवता ज्ञानं लब्धम्। भवता पठितं यत् आयुषः निर्धारणे मारकेशयोः विशिष्य भूमिका वर्तते। प्रायः तयोः मारकेशयोः द्वितीयसप्तमेशयोः दशान्तर्दशायां तयोरन्यतरः आयुषः नाशं करोति। तदतिरिच्य व्ययेश अष्टमेश शनीनामपि मारकत्वं भवता गतपाठे ज्ञातं। तदनु तस्य आयुषः समाप्तिः अथवा मृत्युः कस्मिन् काले भवेत् इति दशान्तर्दशयोरपि सामान्यतया प्रसङ्गवशात् ज्ञानं कृतम्। अत्र अस्मिन् पञ्चमेऽध्याये तु विशिष्य दशान्तर्दशयोः ज्ञानं क्रियते। अर्थात् योगाध्यायोक्तयोगः यदि कुण्डल्यां वर्तते तर्हि तस्य योगस्य फलं कस्यां दशायाम् अन्तर्दशायां लभ्येत जातकः, अथवा मृत्युः कस्य दशायाम् अन्तर्दशायां वा भवेत्। योगस्य फलावाप्तिकालप्रसङ्गे तु प्रायः योगकारकयोः द्वयोः एकतरस्य दशायाम् अपरस्य अन्तर्दशायां योगस्य फलं विन्दति जातकः। किन्तु कदाचित् स्थानवशात् बलि इतरः ग्रहः अपि अन्यः ग्रहः अपि फलं दातुं शक्तो भवति। इत्थम् अस्मिन् पञ्चमेऽध्याये दशान्तर्दशयोः विषयविवेचनं क्रियते, येन भवतः ज्ञानं स्यात् यत् योगजफलस्य लब्धिः फलावाप्तिः कदा भवेत्, कस्मिन् काले स्यात्, अथवा यदि कश्चन मारकः भवति चेत् तस्य फलं कदा लभ्येत जातकः। तर्हि पाठममुं पठामः। राजयोगकालनिरूपणम्। गतपाठेषु भवता इदमधीतं यत् केन्द्रत्रिकोणाधिपतयः सदोषाः भवन्तु निर्दुष्टाः वा बलिनो भूत्वा मिथः सम्बन्धेन राजयोगफलप्रदाः भवन्ति। तर्हि अयं प्रश्नः मनसि उदीयेत् यत् अस्य योगस्य फलावाप्तिः कस्मिन् काले स्यात्। वस्तुतः एते योगाः तयोः केन्द्रत्रिकोणेशयोः दशान्तर्दशास्तु फलदाः भवन्ति इति तु सामान्यः नियमः। किन्तु कदाचित् तदतिरिच्य योगकारकसम्बन्धविरहितानाम् इतरग्रहाणां दशान्तर्दशायां फलमिदं लभ्यते जातकेन। तथा हि निरूप्यते। दशास्वपि भवेद्योगः प्रायशो योगकारिणोः दशाद्वयी मध्यगतास्तदयुक्शुभकारिणाम् इति। योगकारिणोः योगकारकयोः केन्द्रत्रिकोणस्थानेशयोः तदयुक् तेन योगेन असम्बद्धाः अपि अर्थात् तथापि शुभकारिणां शुभग्रहाः ये तेषां यदि दशाद्वयी मध्यगता ये प्रत्यन्तर सूक्ष्मदशादयः केन्द्रत्रिकोणेशयोः दशा अन्तर्दशयोर्मध्ये पतेयुः तासु दशास्वपि भवेद् योगः। प्रत्यन्तर सूक्ष्मदशादिषु योगः अर्थात् राजयोगः प्रभावितो भवेत्। अत्र प्रायशो इति पदस्य अयमर्थः यत् केन्द्रत्रिकोणेशयोः दशान्तर्दशायाम् अस्य योगस्य फलं तु सर्वदा घटत एव। किन्तु तदतिरिच्य प्रायः तद् योगेन असम्बद्धाः ये शुभग्रहाः तेषां दशास्वपि राजयोगस्य अस्य केन्द्रत्रिकोणेशजनितस्य फलमश्नोति जातकः। अत्र पुनः मनसि शङ्का जागर्ति यत् किं शुभग्रहाणां सम्पूर्णदशाकाले फलम् इदं विन्दति जातकः अथवा कस्मिंश्चित् विशिष्टे कालखण्डे। तदुत्तरयति ग्रन्थकारः यत् योगकारकयोः केन्द्रत्रिकोणेशयोः दशान्तर्दशा यदा यदा प्रचलति तदा तदा तयोः दशान्तर्दशयोर्मध्ये शुभग्रहाणां प्रत्यन्तरसूक्ष्मदशादयः यदा आगच्छन्ति पतन्ति तासु दशासु फलमिदं लभ्यते। अत्र पुनः मनसि शङ्का जायते यत् किं यौ राजयोगौ कुरुतः केन्द्रत्रिकोणेशौ तयोः दशान्तर्दशायां सम्पूर्णं फलं विन्दति जातकः, अथवा किं सः ग्रहः केन्द्रेशः अथवा त्रिकोणेशः स्वस्य दशायाम् अथवा स्वस्य अन्तर्दशायां किं सम्पूर्णम् आत्मफलं प्रयच्छति वा
अत्र ग्रन्थकारः वदति यत् न दिशेयुः ग्रहाः सर्वे स्वदशासु स्वभुक्तिषु शुभाशुभफलं नृणाम् आत्मभावानुसारतः इति। अर्थात सर्वेपि ग्रहाः आत्मभावानुसारतः अर्थात शुभाशुभ प्रकृतिवशात् स्वदशासु स्वभुक्तिषु स्वदशान्तर्दशायां शुभाशुभफलं न दिशेयुः, शुभाशुभफलदायकाः न भवन्ति। वस्तुतः स्वस्वबलानुसारं यत्किमपि शुभाशुभं ग्रहेण देयं भवति तत्सर्वम् असौ स्वदशायां स्वान्तर्दशायां वा न ददाति। विषयेऽस्मिन् स्वदशायां स्वभुक्तौ च नराणां मरणं न हि इति पराशरोक्तवचनं विशिष्य स्मर्तव्यम्। तत्र उच्यते यत् ग्रहः स्वदशायाम् अथवा स्व अन्तर्दशायां जातकस्य मरणं न करोति। अनेन नियमेन यदि दशेशः अन्तर्दशानाथश्च एक एव ग्रहः स्यात् तर्हि तच्छुभाशुभफलं तस्य दशान्तर्दशायां न लभ्येत। किन्तु सर्वमपि फलं न लभ्यते जातकः तथापि नास्ति, अल्पफलं तु प्राप्नुयादेव जातकः। इत्थम् एवं वक्तुं शक्यते यत् स्वस्वबलमाश्रित्य ग्रहाः यावत् जीवनं विविधदशान्तर्दशायां स्वसम्पूर्णं फलं न्यूनाधिकरूपेण वितरन्ति, न तु कस्यचित् एकस्यां दशान्तर्दशायां। यथा सूर्यस्य स्वगृहराशिः सिंहः तथा उच्चराशिः मेषः अस्ति। अयं सूर्यः कुण्डल्यां यदि उभयोः अन्यतरे स्थितो भवेत् तर्हि स्वकीयं सर्वम् उत्तमं फलं असौ स्वदशायाम् अन्तर्दशायामेव न प्रयच्छति। एवमेव नीचं गतः सन्नपि अयं सर्वम् अशुभं स्वदशायाम् अन्तर्दशायां वा न ददाति, अपि तु अल्पमेव ददाति। दशान्तर्दशयोः फलावाप्तिनिरूपणम्। गतश्लोके तु एकः सामान्यनियमः प्रोक्तः यत् ग्रहाः स्वानुरूपं फलं सर्वं स्वदशान्तर्दशायां न यच्छन्ति। सम्प्रति अग्रिमे श्लोके उच्यते यत् दशेशः यदि अन्तर्दशानाथेन सम्बन्धं कुर्यात् अथवा दशान्तर्दशानाथौ निजसधर्मिणौ भवतः तर्हि उभयोः स्थित्योः दशेशः स्वदशाफलं सम्बन्धिनः सहधर्मिणः ग्रहस्य अन्तर्दशायां प्रयच्छति। तथा हि ग्रन्थकारः आत्मसम्बन्धिनो ये च ये वा निजसधर्मिणः तेषाम् अन्तर्दशास्वेव दिशन्ति स्वदशाफलम् इति। ये अर्थात ग्रहाः आत्मसम्बन्धिनः अर्थात येन ग्रहेण सह पूर्वोक्त चतुर्विधसम्बन्धेषु अन्यतमं विदधाति तस्य वा ये ग्रहाः निजसधर्मिणः समानप्रकृतिकः दशेशवत् फलदः यः तस्य च तेषाम् अन्तर्दशास्वेव तेषां पूर्वोक्तानां निजसधर्मिणां स्वसम्बन्धिनां वा अन्तर्दशासु एव अर्थात अन्यत्र न स्वदशायाः फलं दिशन्ति प्रयच्छन्ति। ग्रहाः स्वदशायां स्वान्तरे स्वस्वभावजातराजयोगादिजन्यं फलं न दिशन्ति। किं तर्हि तद्भिन्नं फलं ददाति इत्यपि च न। यतः पूर्वप्रतिज्ञातस्वदशायां स्वसम्बन्धिनः सह धर्मिणः अन्तर्दशायां जातराजयोगफलं ददात्येव ग्रहः, किन्तु स्वदशायाम् अन्तर्दशायां तु यः गुणज अनुगुणज सहायज दृष्टिज मितजानि फलानि तु तद्दास्यत्येव। इत्यनेन इदं निश्च्यूते यद् दशानायकः स्वकीयं राजयोगात् उपलक्षणैः सम्पादितं फलमेव स्वसम्बन्धिनः स्वः धर्मिणो वा अन्तर्दशायां दास्यति। यथा कश्चन राजा वा राज्यश्रेष्ठाधिकारी स्वधर्म गुण स्वभावानुकूलाचरण विश्वस्तैः कर्मचारिभिरेव स्वाभीष्टं कार्यं सम्पादयितुम् आश्वस्तो भवति इति लोकव्यवहारे प्रसिद्धः सिद्धान्तः। तथा हि उच्यते प्राप्ते सम्बन्धि वर्गे वा सधर्मिणि समागते स्वाधिकारफलं केऽपि दर्शयन्ति दिशन्ति च इति सन्दृश्यते लोके तथा ग्रहगणा अपि सम्बन्ध्यन्तर्दशास्वेव दिशन्ति स्वदशाफलम् इति। अर्थात स्वकीयः सम्बन्धी सहधर्मी वा यदा कदाचित् स्वगृहे आगच्छति चेत् केचन तं पुरतः स्वस्य अधिकारस्य प्रदर्शनं कुर्वन्ति। यत् मम गृहे इदं वर्तते, अहम् अस्मिन् विषये अतिप्रवीणः, अस्मिन् विषये मम अधिकारः इति एतत् सर्वं तु लोकप्रसिद्धः व्यवहारोऽयं विद्यते। तथैव ग्रहाणामपि भवति, अर्थात् तेषामपि एतादृशः व्यवहारः अवगन्तव्यः। नाम स्वसम्बन्धिग्रहस्य अन्तर्दशायां दशेशः
स्वाधिकारस्य स्वफलस्य प्रदर्शनं करोत्येव इत्यत्र नास्ति काचित् विचिकित्सा। यदि सधर्मिणः स्वसम्बन्धिनः अन्तर्दशायां दशेशः ग्रहः स्वदशाफलं दिशति तर्हि असम्बन्धिनः विधर्मिणः अन्तर्दशायां दशेशः स्वफलं दास्यति वा न वा इति अयमपि प्रश्नः मनसि उदीयेत्। अस्य प्रश्नस्य समाधानं कुर्वन् ग्रन्थकारः प्राह इतरेषां दशानाथ विरुद्धफलदायिनां तत्तत्फलानुगुण्येन फलान्यूहानि सूरिभिः इति। इतरेषाम् अर्थात ये दशेशेन सम्बद्धाः न स्युः तेषां दशानाथ विरुद्धफलदायिनाम् अर्थात दशेशस्य विरुद्धप्रकृतयः ये ग्रहाः तेषाम् अन्तर्दशायां तत्तत्फलानुगुण्येन दशान्तर्दशयोः तारतम्येन सूरिभिः अर्थात विद्वद्भिः फलानि ऊह्यानि कल्पनीयानि। एतेषां लक्षणं तु एवं वर्तते। नैसर्गिकस्वभावजं स्थिरकारकजनितं गुणजं फलमिति उच्यते। तत्क्रमशः उपस्थाप्यते। यथा प्रथमं पितृनेत्ररोगादिकारकः सूर्यः, एवमेव अन्येऽपि ग्रहाः। द्वितीयं ग्रहः यत्र अर्थात यस्मिन् भावे वर्तते तद्भावजन्यं फलम् अनुगुणमिति। तृतीयं सम्बन्धवशात् जातं फलं योगजमिति। चतुर्थं परस्परं केन्द्रस्थिताः कारकाः भवन्ति येषु एकतमः अन्यानुकूलं फलं पाचयति इति सहायजं फलमिति। पञ्चमं मित्रामित्रदृष्टिजं मिश्रितं दृष्टिजं फलमिति। षष्ठं भावस्थ ग्रहस्वभावानुसारं स्वल्पम् अधिकं मध्यमं वा यत्फलं तन्मितजम् इति। सम्प्रति गुणजादीनाम् उदाहरणम् उपस्थाप्यते। तत्र यथा पूर्वमुक्तं यत् नैसर्गिकस्वभावकारकजन्यं फलं गुणजमिति उच्यते। यथा फलदीपिकायां सूर्यस्य गुणजं फलं प्रस्तौति मन्त्रेश्वरः ताम्रं स्वर्णं पितृशुभफलं चात्मसौख्यप्रतापं धैर्यं शौर्यं समितिविजयं राजसेवाप्रकाशं शैवं कार्यं वनगिरिगतं होमकार्यप्रवृत्तिं देवस्थानं कथयतु बुधस्तैक्ष्ण्यमुत्साहमर्कात्। अर्कात् अर्थात सूर्यात् एते विषयाः विचारणीयाः। के विषयाः अर्थात ताम्रधातोः विचारः, स्वर्णस्य, पितुः शुभाशुभफलं, आत्मनः सौख्यम् अथ च आत्मनः प्रतापं, जातकस्य धैर्यविषये, तस्य शौर्यविषये, सभायां सः विजेता भविष्यति वा न वा इति इदं ज्ञानं, किञ्च राजसेवायां तस्य गतिः कीदृशी भविष्यति इति एतस्य ज्ञानमपि सूर्यादेव भवति। अथ च सः शैवः वर्तते यदि चेत् तत्र कारकः सूर्यः। कार्येषु कथं तस्य प्रवृत्तिः, यस्य कुण्डल्यां सूर्यः प्रबलः सः वनगिरिगतः भवति। अतः तस्मिन् क्षेत्रे तस्य प्रवृत्तेः विषयेपि ज्ञानं सूर्यादपि भवति। होमकार्ये तस्य प्रवृत्तिः कथं वर्तते इति अस्यापि ज्ञानं, देवस्थानविषये तस्य प्रवृत्तिः कथम् इति एतत् सर्वमपि ज्ञानं बुधः अर्कात् कुर्यात्। एतदतिरिच्य तस्य तीक्ष्णतायाः, तीव्रतायाः, क्रूरत्वस्य एवं च उत्साहस्य ज्ञानमपि सूर्यात् भवति। एवमेव फलदीपिकायां शनेः गुणफलम् उच्यते। नाम शनेः किं किं निर्धार्यते। आयुष्यं मरणं भयं च पतितां दुःखावमानाभयान् दारिद्र्यं भृतकापवादकलुषान्याशौ च निन्दापदः स्थैर्यं नीचजनाश्रयं च महिषं तैन्द्रिमृणं चायसं दासत्वं कृषिसाधनं रविसुतात् कारागृहे बन्धनं। रविसुतात् अर्थात शनेः एते विषयाः विचार्यन्ते। आयुष्यस्य, मरणस्य, भयस्य, पतनस्य अर्थात तस्य पापत्वं कथं वर्तते, दुःखस्य, अपमानस्य, भयस्य, दारिद्र्यस्य विचारः शनेरेव भवति। एवमेव कालुष्यस्य, अपवादस्य एवं शौचनिन्दापवादः, अशौचनिन्दापवादः। असौ जातकः शौचप्रकृतिः अथवा अशौचप्रकृतिः, अस्य निर्धारणं शनिना एव भवति। एवमेव निन्दायाः तस्य निन्दा भवति वा न वा, आपदः विचारः अपि, किञ्च स्थैर्यस्य, नीचजनाश्रयत्वस्य, लौहस्य, दासत्वस्य, कृषिसाधनस्य
कारागृहे बन्धनस्य अपि विचारः शनेरेव क्रियते। सम्प्रति अनुगुणज फलम् यथा बृहज्जातके सप्तमस्य चन्द्रस्य उच्यते ईर्षुस्तीव्रमदो मते बहुमतिः इत्यादिकम् अनुगुणजम् इति। अत्रापि बृहज्जातके सुहृदपरिकीयस्वर्क्षतुङ्गस्थितानां फलमनुपरिचिन्त्यं लग्नदेहाधिभावैः सम्यगुपचय विपत्तिः सौम्यपापेषु सत्यः कथयति विपरीतं वृष्णाष्टभेषु इत्यादिना बलतारतम्येन फलं ज्ञेयं। सहायजम् परस्पर केन्द्रस्थकारकजन्यं फलं सहायजमिति कथ्यते। तद्यथा बृहज्जातके स्वर्क्षतुङ्गमूलत्रिकोणगाः कण्टकेषु यावन्त आश्रिताः सर्व एव त अन्योन्यकारकाः कर्मगस्तु तेषां विशेषतः। अर्थात स्वराशौ स्वतुंगे अर्थात स्वोच्चे स्वमूले स्वमूलत्रिकोणे कंटकेषु अर्थात प्रथम चतुर्थ सप्तम लग्नेष्वन्यतमे ये ग्रहाः स्थिताः भवन्ति ते परस्परम् अन्योन्यकारकाः भवन्ति। तत्रापि विशिष्य कर्मगः एवं परस्परं कारको भूतः सन् एकः अन्यस्य दशायां स्वान्तरदशायाम् उभयग्रहजनितं मिश्रितफलं वा परस्परकारकेषु एकतरदशाकालभावे अन्यकारकग्रहदशायां स्वान्तरेऽपि तत्फलं परिपाचयति। दृष्टिजफलं सम्प्रति दृष्टिजफलविषये उच्यते। सिंहस्थश्चन्द्रः सूर्यदृष्टः भवति चेत् सक्रोधः जातकः भवति। भौमदृष्टः नरपतिसम्मतः बुधदृष्टः निधीशः स्यात् इत्येवं दृष्टिजं फलम् अवगन्तव्यम्। मितजं यो यत्र तिष्ठति तद्भावजं फलं बलानुसारं ददाति। यथा फलदीपिकायां लग्नेश्वरो यद्भवनेशयुक्तो यद्भावगस्तस्य फलं ददाति भावे तदीशे फलभाजितेन भावेन सौख्यं व्यसनं बलेन। अर्थात लग्नेश्वरः यद्भवनेशयुक्तः भवति अथवा अर्थात यस्य भावस्य अधिपेन सह भवति तस्य भावस्य अथवा यस्मिन् भावे सह तिष्ठति तस्य भावस्य फलं ददाति। योगजं फलं सम्बन्धचतुष्टयेषु एकतमसम्बन्धवशात् जनितं फलं योगजफलमिति उच्यते। तस्यापि ज्ञानं दशान्तरदशाकालनिर्धारणे करणीयम्। अत्र श्लोके सधर्मिणा इति पदमागतं। तद्व्याख्यायति महर्षिपराशरः त्रिषडाये शास्त्रिकोणेशौ द्वितीयसप्तमाधिपौ लग्नेशसप्तमेशौ वा तथा धनव्ययाधिपौ तृतीयलाभभावेशौ बन्धुराज्याधिपावपि तथा षष्ठाष्टमेशौ च भवेतां सहधर्मिणौ। अर्थात त्रिषडायेशः त्रिकोणेशश्च द्वितीयेशः सप्तमेशश्च लग्नेशः सप्तमेशश्च एवमेव धनेशः व्ययेशश्च किञ्च तृतीयेशः लाभेशश्च अथ च चतुर्थेशः दशमेशश्च एवमेव षष्ठेशः अष्टमेशश्च परस्परं साधर्मिणौ भवेताम्। तयोः प्रकृतिः प्रायः समाना भवेत्। तदतिरिच्य ग्रहेषु अपि परस्परं तुल्यप्रकृतिः ययोः येषां ग्रहाणां भवति तेऽपि सहधर्मिणः इति उच्यन्ते। दशाफले वैशिष्ट्यम् त्रिकोणेशकेन्द्रेशयोः पारस्परिकसम्बन्धेन यः राजयोगो उत्पद्यते तस्यैव परिपाककालविषये उच्यते ग्रन्थकारेण। स्वदशायां त्रिकोणेश भुक्तौ केन्द्रपतिश्शुभं दिशेत्सोऽपि तथा नो चेत् असम्बन्धेन पापकृत् इति। केन्द्रपतिः अर्थात् केन्द्रस्य स्वामी चेत् त्रिकोणेशेन सह सम्बन्धः भवेत् तर्हि स्वदशायां स्वस्य दशायां त्रिकोणेशभुक्तौ अर्थात् सम्बन्धित्रिकोणेशस्य अन्तर्दशायां शुभम अर्थात शुभफलं दिशेत् दद्यात्। सोपि अर्थात त्रिकोणेशोपि तथा तथैव अर्थात यदि केन्द्रेशेन सह सम्बन्धं कुर्यात् तर्हि स्वदशायां केन्द्रेशस्य अन्तर्दशायां शुभं यच्छति। नो चेत् अर्थात यदि तयोः मिथः सम्बन्धः न भवेत् तर्हि असम्बन्धेन पापकृत् अर्थात पारस्परिकसम्बन्धाभावात् पापकृत् पापफलं यच्छति। केन्द्रपतिः त्रिकोणेशश्च उभौ दोषगुणादिसमन्वयानन्तरं यदि योगकारकौ स्यातां तदा अनयोः एकतरस्य दशायाम् अन्यः स्व अन्तर्दशायां योगफलं राजयोगादिफलं परिपाचयत्येव इत्यत्र नास्ति कोऽपि सन्देहः। परन्तु तौ केन्द्रत्रिकोणेशौ परस्परं सम्बन्धं विना योगकारकत्वाधिकारबहिर्भूतौ एकः अपरस्य दशायां स्वान्तरे न शुभं फलं दास्यति। अर्थात् सम्बन्धाभावात् स्वदशाफलं परस्य अन्तरे योगजफलं विना स्वस्वभावफलं दातुमेव सक्षमौ भवतः इति पापकृत् इत्यनेन राजयोगभिन्नं स्वस्वभावगुणकारकत्वादिधर्मवशात् यथा योग्यं शुभम अशुभम वा फलं दास्यति इति भावः।
राजयोगान्तर्गत मारकदशाफलम्। आरम्भो राजयोगस्य भवेन्मारकभुक्तिषु प्रथयन्ति तमारभ्य क्रमशः पापभुक्तयः तत्सम्बन्धिशुभानां च तथा पुनरसंयुजां शुभानां तु शुभत्वेन संयोगो योगकारिणाम् इति। अर्थात् राजयोगकारकः ग्रहः स्वसम्बन्धिनः कस्यचिन् मारकेशस्य अन्तरे स्वदशायां राजयोगफलं प्रथामात्रं नाममात्रम् अनुभावयति, न तद् राजयोगसुखसमृद्धिशासनादिकार्यं सम्पादयितुम् अधिकरोत्येव। यथा सम्प्रति प्राप्तमपि प्रधानमन्त्रिपदं शक्तिपरीक्षणे बहुमताभावे पदोपभोगविरतः केवलं भूतपूर्व इति नाम्ना युज्यत इति। पूर्वतोऽपि वैशिष्ट्यं दशाफलम्। शुभस्यास्य प्रसक्तस्य दशायां योगकारकाः स्वभुक्तिषु प्रयच्छन्ति कुत्रचित् योगजं फलम्। योगकारी ग्रहः स्वदशायां स्वसम्बन्धियोगकारिणः अन्तरे स्वकीयदशाफलं ददाति इति पूर्वमुक्तम्। इदानीं तु योगकारकः स्वसम्बन्धिनः सह धर्मिणः प्रसक्तस्य शुभस्य शुभकारकस्य दशायां स्वान्तरेऽपि स्वीययोगजफलं परिपाचयत्येव इति कुत्रचित् शब्दस्य अर्थः। सम्प्रति राहुकेतुदशाफलविशेषः। राशीशत्वाभावात् अपि उभौ राहुकेतु योगकारकौ भवतः। तदत्र उच्यते तमोग्रहौ शुभारूढौ असम्बन्धेन केनचित् अन्तर्दशानुसारेण भवेतां योगकारकौ इति। राहुकेतुश्च यत्र तिष्ठतः तद्भावस्याधिपत्यं कुरुतः। तेन उभौ शुभारूढौ त्रिकोणस्थौ चेत् शुभौ शुभकारकौ भवतः। तत्र त्रिकोणस्थौ केनापि केन्द्रेशेन सम्बन्धं कृत्वा योगकारकौ भवतः। तयोरपि योगजं फलं पूर्वोक्तविधिना भवति इति भावः। अपि च योगकारकौ च इमौ योगकारिणा केनापि सम्बन्धरहितौ सतौ अपि योगकारिदशायां स्वान्तरे वा स्वदशायां योगकारिणः अन्तर्दशायां योगजफलं शुभमेव प्रयच्छतः। पूर्वं तु तयोः शुभसम्बन्धेन शुभफलमुक्तम्। इदानीम् असम्बन्धेऽपि शुभस्थानस्थितिवशात् योगकारिग्रहानुकूलं शुभमेव फलं भवति इति सहधर्मित्वात् न पुनरुक्तिदोषः अवगन्तव्यः अत्र। पापदशाफलम्। पापाः यदि दशानाथाः शुभानां तदसंयुजां भुक्तयः पापफलदाः तत्संयुक्शुभभुक्तयः भवन्ति मिश्रफलदा भुक्तयो योगकारिणाम् अत्यन्तपापफलदा भवन्ति तदसंयुजाम् इति। दशानाथाः यदि पापाः तदा ते स्वसम्बन्धरहितानां शुभकारकाणाम् अन्तरेषु पापम् अशुभं फलं प्रयच्छन्ति। यतः ते स्वाधिकारान्तर्वर्ति शुभकारकस्य ग्रहस्य अन्तरे स्वाधिकारबलेन स्वानुकूलं पापफलमेव परिपाचयन्ति। अपि च ते पापाः दशानायकाः स्वसम्बन्धवतां शुभकारकत्वम् उपगतानां च अन्तरे शुभाधिकाल्पपापमिश्रितं फलं ददति। मारकदशा वैशिष्ट्यं। सत्यपि स्वेन सम्बन्धे न हन्ति शुभभुक्तिषु हन्ति सत्यप्यसम्बन्धे मारकाः पापभुक्तिषु इति। मारकेशः स्वसम्बन्धिनः शुभस्य शुभकरस्य अन्तर्दशायां स्वदशायां न मारयति, किन्तु सम्बन्धाभावेपि प्रकृत्याभावाधिपत्येन च पापस्य पापग्रहस्य अन्तरे मारयत्येव। यतः मारकेशः मारणकार्यरूपदुष्कर्मकर्तृत्वात् स्वयं क्रूरतमः क्रूरकर्मकर्तृत्वस्वभावात् सहधर्मित्वात् पापान्तरे मारयति एव चेत् तदा सम्बन्धवतां पापान्तरे तु कथं न मारयति, अर्थात् अवश्यमेव मारयति। शनि शुक्र परस्पर दशान्तर्दशा फलविशेषः। परस्परदशायां स्वभुक्तौ सूर्यज भार्गवौ व्यत्ययेन विशेषेण प्रतिशेष्टां शुभाशुभम् इति। शनिशुक्रौ परस्परम् एकतरस्य दशायां स्वान्तरे स्वकीयान्तर्दशाफलम् उत्कर्षेण पाचयतः। अर्थात् दशास्वामी स्वदशायाम् अन्तर्दशेशस्यैव फले समुत्कर्षं सम्पादयति। पूर्वं तु दशेशः स्वसम्बन्धिनः अन्तरे स्वीयं फलं प्रयच्छति, किन्तु ग्रन्थसिद्धान्तेन इदानीं तद्विपरीतं शुक्रः स्वदशायां शन्यन्तरे शनिस्वभावानुकूलं शनेः फलस्यैव उत्कर्षेण पाचयति इति पूर्वतो वैशिष्ट्यम्। एवमेव शनिरपि एवं चेत् तदा ग्रन्थप्रतिपादितसिद्धान्तविरुद्धम् इति। अत्र वदतो व्याघात एव जायत इति न, यतो हि यस्यां कस्यामपि कुण्डल्यां परस्परराशिवशात् एकः अन्यस्य सम्बन्धी भवति इति नैसर्गिकमित्रत्वाच्च।
पश्यन्तु, वृष तुला मकर कुम्भाणां परस्पर केन्द्र त्रिकोण संबंधः तथा नैसर्गिक मित्रत्वं चास्ति। तेन अत्र तयोः शनिशुक्रयोः परस्परं नित्यत्व नैसर्गिक संबंधः स्यात्। अतः तेन इदं ग्रन्थसिद्धान्त विरुद्धं न, यत्तयोरेकतरः अंतरस्यैव फलपरिपाकोत्कर्षे सहायको भवति, न तु स्वदशाफलम् इत्येवं रूपं यत्तयोरेकतरान्तरस्यैव फलपरिपाकोत्कर्षे सहायको भवति, न तु स्वदशाफलम् इत्येवं रूपं वैपरीत्युत्कर्षरूपवैशिष्ट्यञ्च इति नीरक्षीरवद्विचारणीयम्। अथवा पूर्वसिद्धान्तेन दशास्वामी स्वकीयं दशाफलं स्वसम्बन्धिनः अन्तरे पाचयति, किन्तु इदानीम् अन्तर्दशानायक एव दशास्वामी फलमुद्देश्य स्वफलम् उत्कर्षेण पाचयति इति विपरीतमुत्कर्षञ्च शनिशुक्रयोः विज्ञेयम्। विशिष्टराजयोगलक्षणं तदुच्यते। कर्मधर्माधिनेतारौ अन्योन्याश्रय संस्थितौ राजयोगाविति प्रोक्तं विख्यातो विजयी भवेत्। लग्नकर्माधिनेतारौ अन्योन्याश्रय संस्थितौ राजयोगाविति प्रोक्तं विख्यातो विजयी भवेत्। कर्मनेता अर्थात दशमेशः, यतो हि कर्मणः विचारः दशमभावात् भवति। धर्मनेता नवमेशः, यतो हि धर्मणः विचारः नवमभावात् भवति। इत्थं नवमदशमेशौ यदि अन्योन्याश्रय संस्थितौ भवतः, अर्थात नवमेशः दशमेशस्य राशौ, दशमेशः नवमेशस्य राशौ स्यात्, तर्हि अयं प्रकृष्टतमः राजयोग इति उच्यते। अस्मिन् योगे उत्पन्नः जातकः सर्वत्र विजयी विख्यातः भवति। एवमेव लग्नकर्माधिनेतारौ नाम लग्नेशः अथ च दशमेशः यदि अन्योन्याश्रय संस्थितौ भवतः, अर्थात लग्नेशः दशमेशस्य एवं दशमेशः लग्नेशस्य राशौ भवेत्, तर्हि अपि अयं राजयोग उत्पद्यते। अत्र लग्नेशस्य गणना त्रिकोणेशत्वेन भविष्यति, अथ च कर्मेशस्तु केन्द्रेशः भवत्येव। तर्हि केन्द्रत्रिकोणेशयोः अत्रापि सम्बन्धः अभूत्। अनेन हेतुना लग्नकर्मेशयोः परस्परसम्बन्धवशात् विशिष्य अन्योन्याश्रययोगसम्बन्धवशात् यः योगः उत्पद्यते सः विशेषतया फलदायकः भवति इति भावः। धर्मेशः लग्ने लग्नेशश्च धर्मे इति व्यत्ययसम्बन्धे सति जातकः जगद्विख्यातो विजयी भवति, वा कर्मेशः लग्ने लग्नेशश्च कर्मेऽपि स्यात् तदापि विख्यातो विजयी भवेत्। परन्तु अत्र प्रथमयोगे तु केन्द्रत्रिकोणेशसम्बन्धात् प्राप्तयोगे ग्रन्थसिद्धान्तानुकूलत्वं जायते। द्वितीये तु लग्नं दशमश्च उभौ केन्द्रे आयातः, तदा केन्द्रेशयोः परस्परसम्बन्धेन योगाभाव इति यथाशास्त्रं व्यर्थतो व्याघात इव जायते महान् दोषः। किन्तु एवं न, यतो हि लग्नस्य देहलीदीपकन्यायेन केन्द्रे त्रिकोणेऽपि ग्रहणं भवति। तत्र धर्मेशेन सह लग्नेशस्य केन्द्रेशत्वं दशमेशेन सह त्रिकोणेशत्वं जायते इति योगसिद्धं याथातथ्यं न वदतो व्याघात एव। अपि च त्रिकोणशब्दः त्रिभुजस्य अन्वर्थको, यथा त्रिभुजाकृतिरेव लग्नपञ्चम नवमानां स्थानेषु गताभिः त्रिभिः रेखाभिः जाता आकृतिरेव त्रिभुजं भवति। तत्र बिन्दुत्रयगतस्थानत्रयमेव त्रिकोणत्वेन कल्पने यथा प्रसङ्गं साधु इति। पूर्वमपि योगाध्याये स एव शुभसन्धाता इत्युक्तत्वात् त्रिकोणस्य शुभत्वप्रतिपादनात् एव अष्टमेशे शुभत्वं स्यात् इति यथाशास्त्रं साध्वेव उक्तं। सम्प्रति विषयसङ्ग्रहः। मित्राणि, एतावता अस्मिन् पाठे भवता दशान्तर्दशयोः विषये ज्ञानं लब्धं। भवता इदम् अधीतं यत् यदि राजयोगः केन्द्रत्रिकोणेशयोः सम्बन्धवशात् उत्पद्यते तर्हि तस्य राजयोगस्य फलावाप्तिः कस्मिन् काले स्यात्, कस्य दशायां कस्य अन्तर्दशायां भवेत्। तत्र आदौ भवता ज्ञातं यत् केन्द्रत्रिकोणेशयोः सम्बन्धात् यदि योगोऽयम् उत्पद्यते तर्हि तयोरेकतरस्य दशायाम् अन्यतरस्य अन्तर्दशायां फलमिदं लभ्येत। तत्र पुनः कश्चन सामान्यः नियमः प्रोक्तः यत् कोऽपि ग्रहः स्वस्य दशायां स्वस्य च अन्तर्दशायां सम्पूर्णं फलं न प्रयच्छति, अपि तु यावत् जीवनं विविधग्रहाणां दशान्तर्दशासु सः स्वस्य सम्पूर्णं फलं जातकाय यच्छति। पुनः अग्रे अस्माभिः ज्ञातं यत् दशानाथः सहधर्मिणः स्वसम्बन्धिनः ग्रहस्य अन्तर्दशायां स्वस्य सम्पूर्णं प्रभावं प्रकटयति। सहधर्मिविषये विस्तरेण विचारः अत्र कृतः यत् गुणजसम्बन्धेन, मितजसम्बन्धेन, दृष्टिजसम्बन्धेन
इति एवं क्रमेण विविधसम्बन्धवशात् ग्रहाः परस्परं सहधर्मिणः भवन्ति। तर्हि तादृशेषु सहधर्मिग्रहेषु अन्यतरस्य यदि ग्रहस्य अन्तर्दशा प्रचलेत् तर्हि तस्याम् अन्तर्दशायां दशे सः स्वस्य सम्पूर्णं प्रभावं प्रकटयति। अग्रे भवता ज्ञातं यत् मारकप्रसङ्गविषये यदि कोऽपि मारकेशः राजयोगं जनयेत् तर्हि तस्यां स्थितौ आदौ तु अन्तर्दशायां सः राजयोगस्य फलं प्रददाति, किन्तु अन्तर्दशायाः अन्तिमे खण्डे सः मारकेशस्य फलमपि प्रयच्छति। भवता इदमपि ज्ञातं यत् शनिशुक्रयोः विषये किमपि वैशिष्ट्यं वर्तते। शनिः स्वदशायां शुक्रस्य अन्तर्दशायां शुक्रस्य पूर्णं फलं प्रकर्षेण ददाति, अथ च शुक्रः स्वदशायां शनेः अन्तर्दशायां शनेः पूर्णं फलं प्रकर्षेण ददाति। इति एवं रीत्या भवता अस्मिन् पाठे दशान्तर्दशयोः विषये सम्यक्तया ज्ञानं लब्धम् इति शं धन्यवादः।